श्रीत्रैलोक्यमङ्गलात्मकं नाम लक्ष्मीस्तोत्रम्। नमः कल्याणदे देवी नमोऽस्तु हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायाघृताताङ्गे नमोऽस्तु हरिवल्लभे। सर्वेश्वरी नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवदुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णवानन्दप्रदे मातर् लक्ष्मीदेवी नमोऽस्तु ते। षड्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्राह्मणादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तु ते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चानः समृद्धिः स्यात् वर्धमानो दिने दिने। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यनेन गोपयेत्। त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकम्। पठनाद्धारणान्मर्त्यस्त्रैलोक्येश्वर्यवान् भवेत् यद्धृत्वा पठनाद्देवा सर्वेश्वर्यमवाप्नुयुः। ब्रह्मा विष्णुश्च रुद्रस्य धारणा पठनाद्यतः सृजत्यवति हरत्येव कल्पे कल्पे पृथक् पृथक्। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमनयोन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसे तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशतं चास्य पुरुषर्या विधि स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्तां धारयेद्यदि कण्ठे वा दक्षिणे बाह्यो सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः। अस्यापि पठनात् सद्य कुबेरोऽपि धनाधिपः इन्द्राद्या सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सकृत् पठेत् संवत्सरकृतायास्तु पूजाया फलमाप्नुयात्। यो धारयति पुण्यात्मा
त्रैलोक्यमङ्गलं त्वदिं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्ये विजयी भवेत् पुरुषो दक्षिणो बाहो नारी वामभुजे तथा ब्रह्मास्त्रादीनि सहस्राणि नैव कृतन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः एतत्तु स्तोत्रं ज्ञात्वा योर्चर्येत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य शोचिरान् मृत्युमाप्नुयात् यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेदुभयो सन्ध्यो तस्य विघ्नो न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामाप्नोति देवी पुत्रम् इवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत्सु दुर्लभम् शठाय भक्तिहीनाय निन्दिकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितम् दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धय क्रमात् मन्त्रः पराङ्मुखायान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यतेन गोपयेत् गोरोचन कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेन् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् विश्यासी रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिः स्यात् सत्यं सत्यं महेश्वरी षट्सहस्र प्रमाणेन प्रत्यहं प्रजपे सदा षण्मासैर्वा त्रिभिर्मासे खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्र मदनो धनवान् भवेत् आरोग्ये बलमास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नीं हरिप्रिया बहुना किमिहोक्तेन तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधम् लक्ष्मीस्तोत्रं महापुण्यं संसारानवतारकम् ऋजवेषु चरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदम् नमः कल्याणदे देवी नमोऽस्तु हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते नमो मायागृताताङ्गी
नमोऽस्तु हरिवल्लभे। सर्वेश्वरी नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवदुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तु ते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णवानन्दप्रदे मातर् लक्ष्मीदेवी नमोऽस्तु ते। षड्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्राह्मणादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तु ते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तु ते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चानः समृद्धिः स्यात् वर्धमानो दिने दिने। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यनेन गोपयेत्। त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकम्। पठनाद्धारणान्मर्त्यस्त्रैलोक्येश्वर्यवान् भवेत् यद्धृत्वा पठनाद्देवा सर्वैश्वर्यमवाप्नुयुः। ब्रह्मा विष्णुश्च रुद्रस्य धारणा पठनाद्यतः सृजत्यवति हरत्येव कल्पे कल्पे पृथक् पृथक्। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमनयोन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसे तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशतं चास्य पुरुषर्या विधि स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्तां धारयेद्यदि कण्ठे वा दक्षिणे बाह्यो सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः। अस्यापि पठनात् सद्य कुबेरोऽपि धनाधिपः इन्द्राद्या सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सकृत् पठेत् संवत्सरकृतायास्तु पूजाया फलमाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्वदिं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः। सर्वैश्वर्ययुतो भूत्वा त्रैलोक्ये विजयी भवेत्। पुरुषो दक्षिणो बाहो नारी वामभुजे तथा
ब्रह्मास्त्रादीनि सहस्राणि नैव कृतन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः एतत्तु स्तोत्रं ज्ञात्वा योर्चर्येत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य शोचिरान् मृत्युमाप्नुयात् यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेदुभयो सन्ध्यो तस्य विघ्नो न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामाप्नोति देवी पुत्रम् विवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत्सु दुर्लभम् शठाय भक्तिहीनाय निन्दिकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितम् दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धय क्रमात् मन्त्रः पराङ्मुखायान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यतेन गोपयेत् गोरोचन कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेन् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् विश्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिः स्यात् सत्यं सत्यं महेश्वरी षट्सहस्र प्रमाणेन प्रत्यहं प्रजपे सदा षण्मासैर्वा त्रिभिर्मासे खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्र मदनो धनवान् भवेत् आरोग्ये बलमास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नीं हरिप्रिया बहुना किमिहोक्तेन तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधम् लक्ष्मीस्तोत्रं महापुण्यं संसारानवतारकम् ऋजवेषु चरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदम् नमः कल्याणदे देवी नमोऽस्तु हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते नमो मायाघृताताङ्गी नमोऽस्तु हरिवल्लभे सर्वेश्वरी नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते
उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तुते विचित्रवसने देवी भवदुःखविनाशिनी कुचभारनते देवी लक्ष्मीदेवी नमोऽस्तुते साधकाभीष्टदे देवी अन्नदानरते नघे विष्णवानन्दप्रदे मातर्लक्ष्मीदेवी नमोऽस्तुते षड्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्राह्मणादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तुते देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तुते पूजाकाले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चानः समृद्धिः स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यनेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकम् पठनाद्धारणान्मर्त्यस्त्रैलोक्येश्वर्यवान् भवेत् यद्धृत्वा पठनाद्देवा सर्वैश्वर्यमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रस्य धारणा पठनाद्यतः श्रीजत्यवती हरत्येव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात् प्रीतिमनयोन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसे तस्य सत्यं सत्यं न संशयः अष्टोत्तरशतं चास्य पुरुषर्या विधि स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्तां धारयेद्यदि कण्ठे वा दक्षिणे बाह्यो सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः अस्यापि पठनासद्य कुबेरोऽपि धनाधिपः इन्द्राद्या सकला देवा धारणात् पठनाद्यतः पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सकृत् पठेत् संवत्सरकृतायास्तु पूजाया फलमाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्वदिम् स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्ये विजयी भवेत् पुरुषो दक्षिणो बाहो नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनम् पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः एतत्तु स्तोत्रं ज्ञात्वा योर्चर्येत् जगदीश्वरीं
दारिद्र्यं परमं प्राप्य शोचिरान् मृत्युमाप्नुयात्। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेदुभयो सन्ध्यो तस्य विघ्नो न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्। सर्वत्र पूजामाप्नोति देवी पुत्रम् विवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदम्। यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः। गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं। सर्वत्र सुलभा विद्या स्तोत्रमेतत्सु दुर्लभम्। शठाय भक्तिहीनाय निन्दिकाय महेश्वरी। न्यूनाङ्गे अतिरिक्ताङ्गे क्रूरे मिथ्याभिभाषिणे। यत्र तत्र न वक्तव्यं मया तु परिभाषितम्। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धय क्रमात्। मन्त्रः पराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यतेन गोपयेत्। गोरोचन कुङ्कुमेन भूर्जपत्रे महेश्वरी। लिखित्वा शुभयोगे च ब्रह्मेन्द्रो व्यधृतौ यथा। कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च। पठित्वा भोजयेन् विप्रान् धनवान् वेदपारगान्। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद् विश्यासि रात्रौ भक्तिपरायणः। तस्य सर्वार्थसिद्धिः स्यात् सत्यं सत्यं महेश्वरी। षट्सहस्रप्रमाणेन प्रत्यहं प्रजपे सदा। षण्मासैर्वा त्रिभिर्मासे खेचरो भवति ध्रुवम्। अपुत्रो लभते पुत्र मदनो धनवान् भवेत्। आरोग्ये बलमास्तस्य राजा च दासतामियात्। य एवं कुरुते धीमान् स एव कमलापतिः। स एव श्रीमहादेवस्तस्य पत्नीं हरिप्रिया। बहुना किमिहोक्तेन तवस्यास्य प्रसादतः। धर्मार्थकाममोक्षं च लभते नात्र संशयः। इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधम्। लक्ष्मीस्तोत्रं महापुण्यं संसारानवतारकम्। ऋजवे सुचरित्राय विष्णुभक्तिपराय च। दातव्यं च प्रयत्नेन परमं गोपनं त्विदम्। नमः कल्याणदे देवी नमोऽस्तु हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मीदेवी नमोऽस्तु ते। नमो मायाघृताताङ्गी नमोऽस्तु हरिवल्लभे। सर्वेश्वरी नमस्तुभ्यं लक्ष्मीदेवी नमोऽस्तु ते। महामाया विष्णुधर्म पत्नीरूपे हरिप्रिये। वाञ्छादात्री सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते। रत्नाधारे सुरेशानि लक्ष्मीदेवी नमोऽस्तु ते। विचित्रवसने देवी भवदुःखविनाशिनी। कुचभारनते देवी
लक्ष्मीदेवी नमोऽस्तुते। साधकाभीष्टदे देवी अन्नदानरते नघे विष्णवानन्दप्रदे मातर्लक्ष्मीदेवी नमोऽस्तुते। षड्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्राह्मणादिस्वरूपे च लक्ष्मीदेवी नमोऽस्तुते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मीदेवी नमोऽस्तुते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरम् तस्य चानः समृद्धिः स्यात् वर्धमानो दिने दिने। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यनेन गोपयेत्। त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकम्। पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत्। यद्धृत्वा पठनाद्देवा सर्वैश्वर्यमवाप्नुयुः। ब्रह्मा विष्णुश्च रुद्रस्य धारणा पठनाद्यतः सृजत्यवति हरत्येव कल्पे कल्पे पृथक् पृथक्। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमनयोन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसे तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशतं चास्य पुरुषर्या विधि स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्तां धारयेद्यदि कंठे वा दक्षिणे बाह्यो सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः। अस्यापि पठनात् सद्य कुबेरोऽपि धनाधिपः इन्द्राद्या सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सकृत् पठेत् संवत्सरकृतायास्तु पूजाया फलमाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्वदिं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः। सर्वैश्वर्ययुतो भूत्वा त्रैलोक्ये विजयी भवेत्। पुरुषो दक्षिणो बाहो नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः। एतत्तु स्तोत्रं ज्ञात्वा योर्चर्येत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य शोचिरान् मृत्युमाप्नुयात्। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेदुभयो सन्ध्यो तस्य विघ्नो न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्।
सर्वत्र पूजामाप्नोति देवी पुत्रम् विवक्षितौ। एतत् स्तोत्रम् महापुण्यम् धर्मकामार्थसिद्धिदम् यत्र तत्र न वक्तव्यम् गोपितव्यम् प्रयत्नतः। गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितम् सर्वत्र सुलभा विद्या स्तोत्रमेतत्सु दुर्लभम्। शठाय भक्तिहीनाय निन्दिकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यम् मया तु परिभाषितम्। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धय क्रमात् मन्त्रः पराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यतेन गोपयेत्। गोरोचन कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो व्यधृतौ यथा। कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेन् विप्रान् धनवान् वेदपारगान्। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद् विश्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिः स्यात् सत्यं सत्यं महेश्वरी। षट्सहस्रप्रमाणेन प्रत्यहं प्रजपे सदा षण्मासैर्वा त्रिभिर्मासे खेचरो भवति ध्रुवम्। अपुत्रो लभते पुत्र मदनो धनवान् भवेत्। आरोग्ये बलमास्तस्य राजा च दासतामियात्। य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नीं हरिप्रिया। बहुना किमिहोक्तेन तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः। इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधम् लक्ष्मीस्तोत्रं महापुण्यं संसारानवतारकम्। ऋजवेषु चरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदम्। श्रीशङ्करभाषितं त्रैलोक्यमङ्गलनाम लक्ष्मीस्तोत्रम्। श्रीलक्ष्म्यार्पणमस्तु। ॐ श्रीलक्ष्म्यै नमः।